नमस्कारः मित्राणि। अद्य वयं मूल्यशिक्षायाः अर्थस्य आवश्यकतायाश्च विषये परिचर्चां करिष्यामः। ह्यः वयं वस्तुतः मूल्यशिक्षायाः एकं स्वरूपं दृष्टम् आसीत्, मूल्यं किमिति। अद्य विविधस्तरेषु वस्तुतः मूल्यशिक्षा या प्रदीयते तस्याः मूल्यशिक्षायाः स्वरूपं किम्, अर्थः कः इत्येतेषु सन्दर्भेषु परिचर्चां करिष्यामः। सामान्यतः वयं जानीमः यत् मूल्याधारिता शिक्षायाः अर्थः वर्तते मूल्येषु आधारिता शिक्षा इति। अस्माभिः यथा ज्ञातं यत् मूल्यम् एकं विशिष्टप्रकारकं मानकं वर्तते यत् अस्मान् निर्दिशति यत् आनुपूर्वक्रमेण अस्माभिः कार्याणि कथं सम्पादनीयानि, कस्मै कार्यनिमित्तं वस्तुतः कः क्रमः संस्थाप्येत। यथा अस्माभिः यह चर्चा कृता, भोजनं भ्रमणम् उभयमपि आवश्यकं चेत् आदौ अनिवार्यं किमस्ति, भोजनम् अथवा भ्रमणं। शास्त्रवचनमपि अस्माभिः पठितं, जानीमः अपि यत् शतं विहाय भोक्तव्यं। तर्हि आनुपूर्वेण यदि क्रमं स्थापयामश्चेत् आदौ भोजनम् अनन्तरं भ्रमणम् इति समायाति। अधुना इत्थमेव जीवनस्य यानि कानि अपि कार्याणि भवन्ति तानि अस्माभिः क्रमबद्धरीत्या सम्पाद्यन्ते। यत् कार्यम् अनिवार्यं भवति तद् आदौ कुर्मः, अनन्तरं च यत् आवश्यकं भवति तत् सम्पादयामः। एतेषु मूल्येषु एव आधारिता शिक्षा वस्तुतः मूल्यशिक्षा इति उच्यते। अत्र अनौपचारिकरूपेण छात्रेभ्यः मूल्यशिक्षा दीयते। अत्र मूल्याधारिता शिक्षा वा नैतिकशिक्षा वा केवलं चरित्रनिर्माणशिक्षा, आचरणशिक्षा वा नास्ति, अपितु बालकस्य सर्वाङ्गीणविकासाय दीयमाना शिक्षा मूल्याधारिता शिक्षा इत्युच्यते। मानवीयजीवनं तथा सदाचरणशिक्षा भवति मूल्यशिक्षा। अस्याः नाम नैतिकशिक्षा इत्यपि वक्तुं शक्यते। यथा वयं बालकान् वस्तुतः आदर्शवत् बालकान् शिक्षयामः, यत् शिक्षां दद्मः यत् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारितस्य वर्धन्ते आयुर्विद्या यशोबलम्। एषा मूल्यशिक्षा अस्माभिः बालकेभ्यः प्रदीयते। तर्हि अनया शिक्षया न केवलं ते स्वस्य ये गृहे ज्येष्ठाः सन्ति तेषां सम्माननं कुर्वन्ति, न केवलम् आशीर्वादान् एव स्वीकुर्वन्ति, अपितु स्वस्य कृते आदर्शमूल्यानि अपि अधिगच्छन्ति। भविष्ये तैः अपि यदि अन्येभ्यः वस्तुतः सम्माननं प्राप्तव्यं चेत् आदौ स्वयं कृत्वा प्रदर्शनीयं भवति। अस्माकम् आचरणम् आदर्शवत् स्यात्, तदा एव अन्येपि अस्मान् वस्तुतः सम्माननं दास्यन्ति, सम्माननं करिष्यन्ति। अतः एषा शिक्षा मूल्यशिक्षा। मूल्यं किं, यत् समाजे यदि ज्येष्ठः वर्तते, एकमेव उपवेष्टुं स्थानं वर्तते चेत् आदौ तस्मै देयम्। इत्थं यदा वयं स्वयं कृत्वा प्रदर्शयामः, बालकान् शिक्षारूपेण अपि वदामः, तर्हि तेपि यदा क्वचित् गच्छन्ति, यत्र वयं शिक्षां दातुं न स्मः, तदा इत्थमेव आचरणं करिष्यन्ति। तर्हि सामाजिकाः तान् बालकान् दृष्ट्वा वस्तुतः उत्साहिताः भविष्यन्ति यत् अयं बालकः वस्तुतः स्मृतिवान् वर्तते, आदर्शः वर्तते, अयं बालकः आचरणवान् वर्तते इति। मूल्यशिक्षायाः सम्प्रत्ययस्य विषये परिचर्चां कुर्मश्चेत् सामान्यतः वैल्यू एजुकेशन् इति शब्दः समायाति। अपेक्षानुसारम् अयं शब्दः आधुनिकः वर्तते, अत्यन्तं व्यापकश्च वर्तते। परम्परायां या धार्मिकशिक्षा, नैतिकशिक्षा वा प्रचलिता आसीत् तस्याः अपेक्षया अर्वाचीन मूल्याधारिता या शिक्षा वर्तते, अर्वाचीन मूल्यशिक्षायाः यत् स्वरूपं वर्तते
तत् किञ्चित् भिन्नं वर्तते। मूल्यशिक्षायाः अधुना तात्पर्यमिदं वर्तते यत् मानवानां नैतिक सामाजिक सांस्कृतिक मूल्याधारिता शिक्षा। वस्तुतः नीतिः का वदति, अस्माभिः समाजे कथम् आचरणीयं, समाजस्य वस्तुतः यत् स्वरूपं वर्तते, समाजस्य यत् दर्शनं वर्तते, तद् दर्शनं किं निगदति यत् अस्माभिः कथं प्रवर्तितव्यं, कथम् आचरणं करणीयं, संस्कृतिः का वदति इत्येतेषाम् आधारेण समाजस्य नीति अनुसारेण, समाजस्य दर्शनस्य अनुसारेण, संस्कृतेः अनुसारेण च प्रदीयमाना शिक्षा एव अधुना मूल्याधारिता शिक्षेति कथ्यते। जीवनमूल्यानां कानिचन वैशिष्ट्यानि भवन्ति। साधारणतः मूल्यं किं भवति? अभिरुचिः, सुखम्, इच्छा, कर्तव्यं, नैतिकता, आवश्यकता इत्यादि अर्थेषु एव स्वीकुर्मः। एवं प्रकारेण स्पष्टं भवति यत् अस्माकं विभिन्नैः आचरणैः अस्माकं मूल्यानि निर्धारितानि सन्ति। अस्माभिः उक्तं यत् अधुना मूल्याधारितशिक्षायाः अर्थः वर्तते समाजेन यत् दर्शनं स्वीकृतं वर्तते तस्य दर्शनस्य अनुरूपम् आचरणं व्यवहारः वा। तर्हि समाजे यदि समाजस्य या दृष्टिः वर्तते, या आवश्यकता वर्तते, या अपेक्षा वर्तते, तदनुरूपं यदि वयमपि आचरामः चेत् अस्माकमपि अभिरुचिः तेषु कार्येषु भवति, सामाजिकानाम् अपि दृष्टिः अस्मत्सु सकारात्मिका भवति। तर्हि स्वयमेव सुखं वयम् अनुभवामः, अस्माकम् इच्छा दृढीयान् भवति, कर्तव्यम् अनुकूलं भवति, नैतिकता, आवश्यकता इत्यादि अर्थेषु यस्य मूल्यस्य संग्रहणम् अथवा इत्यादि अर्थेषु मूल्यस्य यः अभिनिवेशः वर्तते, सः अभिनिवेशः एव अस्मान् तोषयति। अग्रे जीवनमूल्यानि एव निर्धारयन्ति यत् कर्तव्यम् अकर्तव्यं च किम् अस्ति। जीवनमूल्यानि वस्तुतः यस्मै वस्तुनः अस्माभिः अधिकं मूल्यं प्रदत्तं वर्तते, यस्य कार्यनिमित्तं, यस्य व्यवहारस्य कृते वरीयताक्रमः दत्तः वर्तते, आदौ यस्य क्रमः समागच्छति तदेव अस्माकं कृते अधिकं मूल्यवान् भवति, अतः तत् कर्तव्यं भवति। समाजं यद् न स्वीकरोति तद् अकर्तव्यं भवति। तर्हि कर्तव्यम् अकर्तव्यं वा इत्यनयोर्विषये मानकं निर्धारयति जीवनमूल्यं। जीवनमूल्यान्येव अस्मासु गतिशीलताम् उत्पादयन्ति तथा अस्माकं व्यक्तित्वनिर्माणे साहाय्यं कुर्वन्ति। गतिशीलताम् उत्पादयन्ति इत्युक्ते तानि एव अस्मान् वस्तुतः प्रातरुत्थाय सायं यावत् स्वस्वकार्येषु प्रवृत्ताः वयं भवामः इति निर्दिशन्ति, अत एव गतिशीलताम् उत्पादयन्ति। अस्माकं व्यक्तित्वनिर्माणे साहाय्यं कुर्वन्ति। यानि यदि मूल्यानि उत्कृष्टतमानि सन्ति चेत् वयं परिश्रमशीलाः भवामः, कार्ये तत्पराः भवामः, अतः अस्माकं व्यक्तित्वमपि उज्ज्वलं सुदृढं च दृश्यते। मूल्यानि व्यक्तित्वे सामाजिक सांस्कृतिक पद्धत्याश्च निर्माणे साहाय्यं कुर्वन्ति। अस्माकं सांस्कृतिकी सामाजिकी च पद्धतिः उत्कृष्टा स्यात् तत्रापि मूल्यानि उपकुर्वन्ति, साहाय्यं कुर्वन्ति। कानिचन मूल्यानि सामाजिके सांस्कृतिके च परिप्रेक्ष्ये परिवर्तितानि भवन्ति। एतानि जीवनमूल्यानि वस्तुतः लाइफ वैल्यू इत्यभिधीयन्ते। जीवनमूल्यानि अस्माभिः स्वयमेव वरीयताक्रमेण स्वस्य कार्यसम्पादननिमित्तं यानि निर्धारितानि तानि अस्माकं जीवनमूल्यानि सन्ति। जीवनमूल्यानि वस्तुतः व्यक्तिगतमूल्यानि अपि कथ्यन्ते, लाइफ वैल्यू इति। वस्तुतः महत्त्वस्य सन्दर्भे यदि परिचर्चां कुर्मश्चेत् मानवानां कृते जीवनमूल्यानां तादृशमेव महत्त्वं वर्तते यथा कस्यचित् वस्तुनः कृते निर्धारितस्य मूल्यस्य कृते भवति। यथा सुवर्णम् अस्माभिः क्रेतव्यं, तर्हि सुवर्णस्य उपलब्धता अल्पीयान् वर्तते, अतः तद् अस्माकं कृते अत्यधिकं मूल्यवान् अस्ति। तद्वदेव मूल्यानां वस्तुतः यस्य व्यवहारस्य उपलब्धता अल्पीयान् वर्तते सः व्यवहारः एव उत्कृष्टतमः, सः व्यवहारः एव मूल्यवान् इति। यत् पदम् अल्पं वर्तते तदेव पदं वस्तुतः अत्यधिकं मूल्यवान् इति।
वक्तुं शक्नुमः। तदेव मानवानां कृते जीवनमूल्यानां तादृशमेव महत्त्वमस्ति यथा कस्यचित् वस्तुनः कृते निर्धारितस्य मूल्यस्य कृते भवति। यथा किञ्चिदपि मूल्यं तस्य वस्तुनः आधारभूतं भवति तथैव जीवनमूल्यानि कस्यचित् मानवस्य पूर्णतायाः सार्थकतायाश्च परिचायकानि भवन्ति। पूर्णता यदि मूल्यानि सन्ति तदा एव जीवनं पूर्णं। मूल्यानि न सन्ति चेत् यथा पशवः जीवन्ति तदेव पशुवत् एव अस्माकमपि जीवनं भविष्यति। अतः एव उत्कृष्टं मूल्यं जीवने संरक्षणीयम् अस्माभिः। अद्य न केवलं भारते अपि तु समस्तेपि विश्वे चिन्तनस्य विषयोऽयं जनानां विशेषतो नवजीवनमूल्यानां संक्षोभो जायमानोऽस्ति। अद्य अविश्वासः, घृणा, अहङ्कारः, आतङ्कवादः, अश्लीलता, बलात्कारः, एड्स् रोग इत्यादीनि मानवमूल्यानां ह्रासस्य प्रत्यक्षोदाहरणानि सन्ति। वस्तुतः आत्मनः तुष्टिनिमित्तं यदा वयम् अन्यान् पीडयामः तदा एतादृश्यः समस्याः समाजे समागच्छन्ति। एतानि तदा एव समागतानि यदा अस्माकं मूल्यानि वस्तुतः अपगतानि ह्रासं प्रति गच्छन्तः सन्ति तदा एव। एतदतिरिच्य अनुशासनहीनता, भ्रष्टाचारः, अनैतिकता इत्येताः जीवनमूल्यानां संक्षोभस्य साक्षीभूताः अंशाः सन्ति। अतः आवश्यकता वर्तते यत् किशोरेषु जीवनमूल्यानां समुचितो विकासो भवेत् येन देशस्य कल्याणं स्यात्। किशोरेषु जीवनमूल्यानां संक्षोभस्य चिन्तायाः प्रमाणमेतदतिरिच्य किं स्यात् यत् सर्वकारेण प्रोफेसर किरीट जोशी महाभागस्य अध्यक्षतायाम् एकस्याः समितेः गठनं कृतम्। सहैवास्मिन् विषये अनेकेषु राज्येषु संगोष्ठीनां कार्यशालानां च आयोजनं क्रियते। राष्ट्रियशिक्षानीत्यामपि वस्तुतः 1986 तमे निर्मितायां नीत्याम् आवश्यकता विषये कथितं यत् अधुना मूल्येषु सततं संक्षोभत्वात् पाठ्यक्रमे परिवर्तनम् आवश्यकम् अस्ति येन शिक्षया सामाजिकानि नैतिकानि च मूल्यानि वर्धयेरन्। अतः अस्माभिः सामान्यतः ध्यातव्यं यत् मूल्यानां महती आवश्यकता भवति। मूल्यानि एव मानवत्वेन व्यवहर्तुं प्रेरयन्ति, न तु यदि मूल्यानि न सन्ति चेत् पशुषु मानवेषु च कश्चन भेदः एव न स्यात्। यदि आवश्यकतायाः विषये विचारं कुर्मः यत् मूल्यशिक्षायाः वस्तुतः का आवश्यकता वर्तते चेत् भारतवर्षं सदैव स्वस्याः कला संस्कृति दर्शनादिकारणेन प्रकाशमानं वर्तते। परञ्च अद्य अनास्थायाः पारस्परिकविश्वासयोः वातावरणे अस्माकं प्राचीनपरम्परा मूल्यानि च क्रमशः ह्रासस्य गर्ते यान्ति। वस्तुतः वयं सर्वेपि स्पर्धां कुर्मः। सा स्पर्धा वस्तुतः समाजस्य विकासनिमित्तं न भवति, अपि तु वैयक्तिकतुष्टिनिमित्तं सा स्पर्धा भवति। तदा अस्माकं मूल्यानि अधोगच्छन्ति। तदस्माभिः अवधेयं यत् वयम् आत्मविकासेन सह समाजस्य विकासनिमित्तमपि ध्यानं यदि दद्मः, समाजस्य विकासनिमित्तं, देशस्य विकासनिमित्तं, राष्ट्रस्य उत्कृष्टतानिमित्तं, तदा एव मूल्यानि अस्माकम् उत्कृष्टतमानि भविष्यन्ति। अधुना आधुनिकतायाः भ्रामक अवधारणा, अस्तित्ववादी जीवनम्, अनात्मपरता, नास्तिकता, पाश्चात्य संस्कृतेः अन्धानुकरणं, तर्कप्रधानं चिन्तनं इत्यादि कारणात् जीवनमूल्यानि पतितानि अभवन्। वस्तुतः चिन्तनं तु कुर्मः, किन्तु तत् चिन्तनं सकारात्मकं न भवति, नकारात्मक, केवलम् आत्मतुष्टिनिमित्तं भवति। पाश्चात्य संस्कृतेः अन्धानुकरणेन अस्माकं भारतीयमूल्यानि वस्तुतः अधोगच्छन्तः सन्ति। अस्तित्ववादी यत् जीवनं वर्तते केवलम् आत्मनः एव अस्तित्वं स्यात् इति यदा एतादृशी विचारधारा समाजे गच्छति चेत् अन्येषाम् उत्कृष्टतां वयं द्रष्टुं न वाञ्छामः। अतः अस्माकं मूल्यानि स्वयमेव अधोगच्छन्ति। तर्हि सोपरि अनास्थायाः परिणामतः आत्मनः नाशः सम्भवति। अर्थात्
स्वस्य आदर्शमूल्यानां स्थाने बाह्यातीतचिन्तनस्य प्रतिष्ठापनं भवति। वस्तुतस्तु अद्य अस्माकं मूल्यानि आच्छादितानि सन्ति, न तु पूर्णतः लुप्तानि। अत एव मानवेषु रागात्मकसम्बन्धः दरीदृश्यते। वस्तुतः भारतीयमूल्यानि न समाप्तानि। इदानीं पुनः वयं सनातनपरम्परां प्रति अनुगच्छामः, तां परम्परां पुनः जीवितुं वाञ्छामः। अतः यत्किमपि आवरणम् अस्ति पाश्चात्यसंस्कृतेः, तां यदि अपसारयामः, तम् आवरणम् अपसारयामश्चेत् नूनमेव पुनः भारतीयसंस्कृतिः अत्र समागमिष्यति। एतस्य महती आवश्यकता वर्तते। संक्रमणकालेऽस्मिन् कर्तव्यस्य अथवा कार्यसंस्कृतेः स्थाने उपभोक्तृसंस्कृतिः समागच्छत्, येन च सम्प्रति स्वतः एव मूल्यानाम् आवश्यकता मानवानां मनसि प्रासङ्गिकरीत्या प्रबलरूपेण च आपतत्। वस्तुतः मूल्यानां ह्रासे विघटने वा कानिचन प्रमुखानि कारणानि सन्ति। तानि कानि चेत् अधुना विकासवादी विचारधारायाः प्रभावतः आध्यात्मिकता आस्थादीनां क्रमशः विघटनं जायते। विज्ञानं प्रति तु वयम् अग्रे सरामः, किन्तु विज्ञानं विश्वासं हन्ति। तर्हि विश्वासोऽपि स्यात् विज्ञानमपि स्यात्, उभयं यदि स्यात् चेत् जीवनम् उत्कृष्टतमं। यथा कश्चन वदति, विज्ञानं वदति यत् ईश्वरः नास्ति, यतोहि प्रमाणं नास्ति। तदेव विज्ञानम् अधीत्य वयं यदि वदामः यत् अस्माभिः अद्य यावत् ईश्वरस्य साक्षात्कारः न कृतः, केवलम् अस्ति अथवा नास्ति, एतस्मिन् सन्दर्भे अस्माभिः वक्तव्यं न दातव्यं। तर्हि विज्ञानमपि उत्कृष्टं भवति, पुनः दर्शनमपि जीवति। किन्तु अद्यत्वे किमस्ति, किञ्चित् विज्ञानं दृष्ट्वा वदामः यत् अयं तु अन्धानुकरणं केवलं करोति, अन्धविश्वासं प्रदर्शयति। तर्हि एतादृशी स्थितिः न स्यात्। पुनः आधुनिकदर्शने मनोविज्ञानक्षेत्रे च मार्क्सवाद, व्यक्तिवाद, अस्तित्ववाद, फ्रायडवाद, भौतिकतावादानां प्रसारः भारतस्य विविधक्षेत्रेषु अधुना दृश्यते। अनेन कारणेन अपि भारते जीवनमूल्यानां ह्रासः दृश्यते। पुनः तर्कणः बौद्धिकतायाश्च आधिक्यं। तर्क स्यात् किन्तु कुतर्कः न स्यात्। बौद्धिकतां तु प्रदर्शयामः, विश्वासं हत्वा बौद्धिकतां यदि प्रदर्शयामः चेत् तेन नास्ति कश्चन लाभः। पुनः औद्योगीकरणं, नगरीकरणं, जनसङ्ख्याविस्फोटः इत्यादीनि कारणानि सन्ति यत् वयं वस्तुतः चिन्तनं प्रति न प्रविशामः, भारतीयसंस्कृतेः रक्षणार्थं न अग्रे सरामः, मूल्यसंवर्धनार्थं न अग्रे सरामः। पुनः राष्ट्रस्य कर्णधारेषु मतवैविध्यं वर्तते। ये राष्ट्रं सञ्चालयन्तः सन्ति तेषु वस्तुतः मतवैविध्यं वर्तते। मतवैविध्यं स्यात् किन्तु अत्र मनभेदः दृश्यते, न तु केवलं मतभेदः। अतः एव एषा स्थितिः अपि भवति यत् वयम् एकस्मिन्नेव कार्ये तन्निमित्तं न सहैव आगच्छामः यत् सः अन्यस्य दलस्य वर्तते, अहम् अन्यस्य दलस्य, किन्तु राष्ट्रहितनिमित्तम् अस्माभिः दलभावनां परित्यज्य भारतीयसंस्कृतेः संरक्षणार्थं, मूल्यस्य संरक्षणार्थं च एकीभूय कार्यं करणीयम्। पुनः सामाजिक-राजनैतिकजीवने व्याप्ताः विघटनकारिण्यः प्रवृत्तयः अस्माभिः दृश्यते एव। अभिवर्धितायाः अनुसुरक्षायाश्च भावना, समाजे वृद्धिं गता स्वार्थभावना, उचितानुचितबुद्धेः ह्रासः, स्वेच्छाचाररूपा मानसिकता, एतानि वस्तुतः मूल्यशिक्षायाः ह्रासस्य कारणानि सन्ति। एतेषु कारणेषु अस्माभिः विचारः करणीयः, पुनः मूल्यशिक्षायाः संरक्षणार्थं यत्नो विधेयः। अस्तु, धन्यवादः सर्वेभ्यः। इतः अग्रे पुनः मूल्यशिक्षायाः क्षेत्राणां विषये अस्माभिः अग्रिमव्याख्याने परिचर्चा करिष्यति। तावत् सर्वेभ्यः